मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ह्यः ध्रुवमपाये अपादानम् अपादाने पञ्चमी इति सूत्रद्वयं वयं पठितवन्तः। अपाये साधनीये ध्रुवम् अवधिभूतं कारकम् अपादानं भवति। अपादाने सति पंचमी विभक्तिः भवति इति सूत्रस्य तात्पर्यम्। तत्र भौतिकरूपेण संयोगपूर्वकः विभागः यत्र वर्तते तादृशसन्दर्भे ध्रुवमपाये अपादानम् इति सूत्रेण अपादानं भवति, पंचमी विभक्तिश्च भवति इति तात्पर्यम्। अग्रे एकं वार्तिकम् आरभ्यते। जुगुप्सा विराम प्रमादार्थानाम् उपसंख्यानम् इति वार्तिकम्। जुगुप्सा विराम प्रमादार्थानाम् उपसंख्यानम् इति पदद्वयमस्ति। वार्तिकं कात्यायनेन नाम वररुचिना लिखितमस्ति। सूत्रं पाणिनिना लिखितमस्ति। भाष्यं पतञ्जलिना लिखितमस्ति। एवं पाणिनीयम् एतद् व्याकरणं भवति। सम्प्रति एतद् वार्तिकमस्ति, वररुचिना लिखितमस्ति। उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते तं ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञा मनीषिणः इति अस्ति। अष्टाध्याय्याम् अनुक्ताः अथवा स्पष्टतया अनुक्ताः वा उक्ताः अपि किञ्चित् अवशिष्टाः वा ये विषयाः सन्ति तान् आधृत्य वार्तिककारः कालान्तरे वार्तिकं विलिख्य पाणिनीयं व्याकरणं पूर्णं कृतवान्। नाम पाणिनिः, वररुचिः एवं पतञ्जलिः इति मुनित्रयं नमस्कृत्य इति वदामः। अतः एतत् मुनित्रयं मिलित्वा पाणिनीयं व्याकरणं भवति। अतः वार्तिकमपि तत्र तत्र ग्रन्थेषु वयं पश्यामः। अत्र ध्रुवमपाये अपादानम् इति सूत्रेण साक्षात् एतादृशविषयेषु अपादानसंज्ञायाम् अप्राप्तायां व्यवहारं दृष्ट्वा वार्तिककारः नियमं करोति। जुगुप्सा विराम प्रमादार्थकाः ये धातवः सन्ति तेषां प्रयोगे अवधिभूतस्य कारकस्य नाम जुगुप्सादिविषयस्य अपादानं भवति इति। जुगुप्सा विराम प्रमादार्थानां धातूनां प्रयोगे
जुगुप्सादि विषयस्य अपादानं भवति इति तात्पर्यम्। तत्र जुगुप्सा इत्युक्ते निंदा इत्यर्थः, घृणा इत्यर्थः। विरामः इत्युक्ते विरतिः। प्रमादः इत्युक्ते प्रमादो नवधानता इति अमरकोशात्। प्रमादः इत्युक्ते अनवधानता, असावधानता इति तात्पर्यम्। एतदर्थकधातूनां प्रयोगे जुगुप्सादिविषयस्य कारकस्य अपादानसंज्ञा भवति। अपादाने पंचमी इति सूत्रेण पंचमी विभक्तिः भवति इति तात्पर्यम्। अत्र जुगुप्सते इति सन्नन्तः धातुः स्वार्थे वर्तते। गुप्तिच्किद्भ्यः सन् इति सूत्रेण सन् प्रत्यये सनाद्यन्ता धातवः इति धातुत्वे जुगुप्सते इति स्वार्थे एव रूपं भवति। निन्दति इत्यर्थः। गुपगोपने निन्दायाम् इत्यर्थः। एवं वि उपसर्गः रमुक्रीडायां रमते। वि इति उपसर्गः अस्ति, अतः व्याङ्परिभ्यो रमः इति सूत्रेण अयं धातुः परस्मैपदी भवति। यतोहि वि इति उपसर्गः अस्ति इति कृत्वा रम धातुः यद्यपि आत्मनेपदी अस्ति तथापि उपसर्गकारणेन व्याङ्परिभ्यो रमः इति सूत्रेण परस्मैपदी भवति। अतः विरमति, अहं विरमामि इति बहुधा भवन्तः प्रयोगं श्रुतवन्तः। केवलं रमते, अहं रमे इत्येव प्रयोगो भवति। प्रमाद्यति प्र उपसर्गः मदी हर्षे विलेपने च इति धातुः। प्रमाद्यति अनवधानं करोति इत्यर्थः। दोषं करोति, प्रमादं करोति, असावधानतां करोति इति तात्पर्यम्। एवं एतेषाम् अथवा एतदर्थकधातूनां प्रयोगे निन्दादिविषयस्य कारकस्य अपादानसंज्ञा भवति इति तात्पर्यम्। उदाहरणं पश्यामः, ज्ञायते। जुगुप्सा इत्यस्य उदाहरणं पापात् जुगुप्सते। पापात् निन्दति नाम पापस्य विषये तस्य घृणा वर्तते, निन्दा वर्तते इति तात्पर्यम्। जुगुप्सा विषयः वर्तते पापम्, अतः पापशब्दस्य अनेन वार्तिकेन अपादानसंज्ञा भवति। अपादाने सति ध्रुवम् अपादाने पंचमी इति सूत्रेण पंचमी विभक्तिः भवति। पापात् जुगुप्सते इति प्रयोगः। एवं पापाद् विरमति नाम पापकार्यं न करोति, पापविषये न प्रवर्तते इत्यर्थः। अत्र विरामस्य विषयः पापम्, अतः पापस्य अनेन वार्तिकेन अपादानसंज्ञा भवति। अपादाने पंचमी। एवं धर्मात् प्रमाद्यति, धर्मविषये सावधानः नास्ति, तस्य अनवधानता विद्यते इति तात्पर्यम्। धर्मात् प्रमाद्यति, प्रमादस्य विषयः अत्र धर्मः, अतः धर्मशब्दस्य अनेन वार्तिकेन अपादानसंज्ञा भवति। अपादाने पंचमी इति जुगुप्सा विराम प्रमादार्थानां धातूनां प्रयोगे जुगुप्सा विराम प्रमाद विषयस्य कारकस्य अपादानसंज्ञा भवति इति तात्पर्यम्। तदेव अर्थः अत्र लिखितः। पापात् जुगुप्सते, जुगुप्सा विषयः पापम्, अतः पापविषये न प्रवर्तते इति अस्य वाक्यस्य अर्थः। पापाद् विरमति इत्यत्र विरामविषयः पापं नाम पापविषये न रमते न प्रवर्तते इत्यर्थः। धर्मात् प्रमाद्यति इत्यत्र प्रमादविषयः धर्मः,
अनवधानविषयः धर्मः, अतः धर्मविषये मुह्यति, दोषं करोति इति अनेन वार्तिकेन अत्र अपादानसंज्ञा उक्ता। अपादाने पंचमी भवति इति। अत्र ध्रुवोपाये अपादानम् इति सूत्रेण अपादानसंज्ञा अत्र वक्तुं न शक्यते, यतोहि पापात् जुगुप्सते, पापात् विरमति अथवा पापात् प्रमाद्यति इत्यादिषु यथा वृक्षात् पर्णं पतति इतिवत् तादृशः विभागः अत्र दर्शयितुं न शक्यते। भौतिकः विभागः अत्र नास्ति, मानसिकविभागो वर्तते। यतोहि पापात् पृथक् भवति, पापात् निन्दायामपि सः पृथक् भवति, दोषविषयेपि धर्मात् पृथक् भवति, तथापि मानसिकः एव अत्र विभागो वर्तते, भौतिकः विभागः अत्र नास्ति इति कृत्वा ध्रुवोपाये अपादानम् इति सूत्रेण अपादानसंज्ञा अत्र न प्रवर्तते। अतः वार्तिककारेण स्पष्टतार्थम् इदं वार्तिकं पुनः आरब्धं। भाष्ये तावत् बौद्धिकम् अपादानमपि स्वीकृत्य एते विषयाः तिरस्कृताः, तथापि प्रपञ्चार्थं भौतिकं विषयं स्वीकृत्य ध्रुवोपाये सूत्रेण अपादानं, मानसिक अपादानत्वं मनसा यत्र विभागो भवति तादृशसन्दर्भे एतादृश वार्तिकैः अथवा अन्यैः सूत्रैः अपादानसंज्ञा विशिष्य प्रतिपाद्यते इति तात्पर्यम्। तस्यापि जिज्ञासा अस्ति, प्रश्नः अस्ति, प्रष्टुं शक्यते। उपसंख्यानम् इति नाम कः? उपसंख्यानम् इत्युक्ते कथनीयं, वक्तव्यम् इत्यर्थः। जुगुप्सा विराम प्रमादार्थानाम् अपादानसंज्ञा वक्तव्या, नाम अपादानं वक्तव्यम् इत्यर्थः। अपादानं कथनीयम्, उपसंख्यानम् इत्युक्ते कथनीयं, वक्तव्यम् इत्यर्थः। किं वक्तव्यम्? अपादानं वक्तव्यं। केषां? जुगुप्सा विराम प्रमादार्थानां धातूनां प्रयोगे जुगुप्सा विराम प्रमाद विषयाणाम् अपादानसंज्ञा वक्तव्या इति तात्पर्यम्। धन्यवादः एवं महोदय, मानसिक अपादाने नाम किम्? हा, मानसिकम् इत्युक्ते इदानीं पश्यतु, वृक्षात् पर्णं पतति इत्यत्र वयं साक्षात् द्रष्टुं शक्नुमः। नाम तत्र पत्रं कथं पतति, पर्णं कथं पतति इति वयं साक्षात् द्रष्टुं शक्नुमः। तद् भौतिकं भवति, मूर्तं भवति। इदानीं पापात् विरमति इत्युक्ते पापं कथं दर्शयितुं शक्यते? पापम् इति कश्चन विषयः, व्यक्तिविशेषः एव खलु दर्शयितुं शक्यते। सः पापं करोति इत्युक्ते, पापं करोति नाम तं जनं, तं पुरुषं, मानवं, मनुष्यं यत्किमपि वा पदार्थं, यं कमपि वा पदार्थं दर्शयितुं शक्नुमः, परन्तु पापं दर्शयितुं शक्नुमः वा? न शक्नुमः। पुण्यं दर्शयितुं शक्नुमः वा? न शक्नुमः। सः पुण्यं करोति, पापं करोति इति वयं वदामः, तर्हि पापं कुत्र अस्ति, पुण्यं कुत्र अस्ति इति दर्शयितुं न शक्नुमः, अमूर्तमस्ति तत्। अतः मानसिकम् इति। सत्यं। पीपीटी मध्ये पीपीटी मध्ये प्रमाद्यते इत्यस्य अर्थः यत् लिखितं तत् किमस्ति इति नावगतं। नाम ग्लपने इति शब्दस्य अर्थः किमस्ति? तत्तु अत्र नास्ति, अत्र सम्बद्धः नास्ति। अर्थद्वयमस्ति धातोः, हर्षे ग्लेपने च। प्रमाद्यते इति शब्दस्य अर्थः किमस्ति? अत्र हर्षे, हर्षे प्र इति उपसर्गात् ग्लपने इति शब्दः अत्र नास्ति वा? एवं।
मदीहर्षे च इति प्रमादः इति वदामः खलु उपसर्गवशात् अर्थः भिद्यते। मोदः मोदः इत्यत्र मुदहर्षे प्रमाद्यति इत्यत्र प्रमादः उपसर्गवशात् तथा अर्थो भवति। प्र इति उपसर्गः अस्ति खलु। आम् प्रमत्तः उन्मत्तः मत्तः एतादृश प्रयोगाः व्यवहारे सन्ति। ततः साक्षात् धातोः अर्थः क्वचित् न भवति, उपसर्गवशात् अपरः अर्थः भवति। यथा अत्र महोदय अधुना अवगतम्। अनवधानता इत्यर्थः प्रकृते। यतोहि प्रमादो नवधानता इति अमरकोशे प्रमादः इत्युक्ते अनवधानता इति लिखितम्। अतः साक्षात् धातोः अर्थः सर्वत्र न भवति, क्वचित् उपसर्गवशात् क्वचित् व्यवहारवशात् धातूनाम् अर्थः भिद्यते। यतोहि धातूनाम् अनेकार्थत्वादित्येव नियमः अस्ति। सन्दर्भानुसारं धातोः अर्थः भिद्यते। उपसर्गवशादपि अवश्यं भिद्यते। प्रहाराहार संहार विहार परिहारवत् इति अस्ति खलु। उपसर्गेण धात्वर्थः बलादन्यत्र नीयते, प्रहाराहार संहार विहार परिहारवत् इति। हरति प्रहारः आहारः विहारः संहारः एवं रूपेण उपसर्गवशात् यथा अर्थः भिद्यते तथा अत्रापि अर्थः भिद्यते इति तात्पर्यम्। अन्यत् ओके, तर्हि वयम् अग्रे पठामः। कानिचन उदाहरणानि वयं पश्यामः। अधर्मात् जुगुप्सते, अधर्म विषये निन्दां करोति इति तात्पर्यम्। अधर्मात् विरमति, अधर्मे तस्य प्रवृत्तिः नास्ति। कर्तव्यात् विरमति, ड्यूटीतः कर्तव्यात् कार्यात् विरमति इति तात्पर्यम्। कार्ये न प्रवर्तते, कार्यं न करोति इति। कथनात् विरमति, वक्तव्यात् विरमति, विरमामि इति वदामः वयं। भाषणात् विरमामि, वक्तव्यात् विरमामि, कथनात् विरमामि इति। अनेनैव वार्तिकेन तत्र अपादानं भवति। कर्तव्यात् प्रमाद्यति, कर्तव्ये आलस्यं, कर्तव्ये अनवधानता, कर्तव्ये दोषः इति तात्पर्यं। कर्तव्यात् प्रमाद्यति इति। बहूनि उदाहरणानि वयं काव्यादिषु पश्यामः। स्वाधिकारात् प्रमत्तः इति कालिदासकाव्ये कश्चित् कान्ताविरहगुरुणा स्वाधिकारात् प्रमत्तः। स्वाधिकारात् प्रमत्तः इत्यत्र प्रमाद्यति इत्यस्यैव प्रमत्तः इति रूपमस्ति। यक्षः स्वकीयकर्तव्यात् प्रमत्तः, नाम स्वकीयकार्यात् दुष्टः, नाम यत् कर्तव्यमासीत् तत् न कृतवान्, यत् ड्यूटी आसीत् तस्य तत् न कृतवान् इति तात्पर्यम्। एवमेव पातञ्जलयोगसूत्रेपि शौचात् स्वाङ्गजुगुप्सा, शौचात् शौचकरणात् स्वाङ्गजुगुप्सा, स्वकीय अंगविषये निंदा, अथवा शौचं न करोति यत् शौचविषये निंदा वर्तते इति वा तस्य तात्पर्यम्। एवं बहूनि उदाहरणानि वयं काव्यादिषु गद्यादिषु नाटकादिषु द्रष्टुं शक्नुमः। इति वार्तिकस्य विषयः सम्पन्नः। अग्रे भीत्रार्थानां भयहेतुः इति सूत्रमस्ति। भीत्रार्थानां भयहेतुः,
अत्र ध्रुवमपाये अपादानम् इति अपादानम् इति पदम् अनुवर्तते सर्वत्रापि, यतोहि अपादानप्रकरणमेव अस्ति। भीत्रार्थानां धातूनाम् इत्यर्थः। भयहेतुः भयस्य कारणं, भयहेतुः अपादानं स्यात्। भयहेतुः इति संज्ञिवाचकं पदम्, अपादानम् इति संज्ञावाचकं पदम्। अतः एतत् संज्ञासूत्रमस्ति। सूत्रस्य अर्थः भयार्थानां त्राणार्थानां च धातूनां प्रयोगे भयहेतुः अपादानं स्यात् इति कौमुद्याम् अर्थः लिखितः। चोरात् बिभेति चोरात् त्रायते, भयहेतुः किम् अरण्ये बिभेति त्रायते वा इति कौमुद्यां मूलभागः। अत्र भयहेतुः इति संज्ञि, अपादानम् इति संज्ञा। अतः संज्ञा संज्ञि सम्बन्धबोधकत्वात् इदं संज्ञासूत्रं भवति। एवञ्च सूत्रस्य इदं तात्पर्यं ये भयार्थकाः धातवः सन्ति तेषां प्रयोगे भयस्य कारणं यद्वर्तते तस्य अपादानं भवति। एवं त्रा इत्युक्ते त्राणार्थकाः रक्षार्थकाः ये धातवः सन्ति तेषां प्रयोगेपि भयस्य कारणं यद्वर्तते, रक्षणावसरे एव भवतु भयसन्दर्भे वा भवतु, भयहेतुः भयस्य कारणम् एकं भवति, तस्य अपादानं संज्ञा भवति। भयकारणं भयवाचकं यत् पदं, भयोत्पादकं यद् पदं, तस्य अपादानं भवति इति तात्पर्यम्। उदाहरणं पश्यामः, ज्ञायते। उदाहरणार्थं भयार्थकः धातुः इति निभीभये, बिभेति इति जुहोत्यादिगणे तृतीयगणे विद्यते। त्राणार्थकः त्रैन् पालने इति त्रायते इति वर्तते। तदा भयार्थक इत्यत्र भी धातुः, त्राणार्थक इत्यत्र त्रा धातुः, बिभेति त्रायते इति भीत्रार्थानाम् इत्यत्र वर्तते। बिभेति भयार्थक धातोः उदाहरणमस्ति बालकः चोरात् बिभेति। अत्र भयविषयः, भयहेतुः, भयस्य कारणं किं बालकस्य इत्युक्ते चोरः, चोरात् सः भयं प्राप्नोति। अतः चोरः इति बालकस्य भयहेतुः, भयकारणं। बिभेति इति भयार्थक धातोः प्रयोगः अस्त्येव। अतः भयस्य कारणं यद्वर्तते तस्य अपादानसंज्ञा भवति इति उक्तं। प्रकृते चोरः भयकारणं विद्यते, यतोहि बालकः चोरं दृष्ट्वा बिभेति। अतः चोरशब्दः अथवा चोरपदार्थः अत्र भयहेतुः, तस्य अपादानसंज्ञा भवति। अपादाने पंचमी चोरात् इति। बालकः चोरात् त्रायते। चोरात् इति त्राणार्थकः धातुः, रक्षणार्थकः धातुः। अत्रापि बालकस्य भयहेतुः, अत्रापि तस्मात् रक्षति खलु। अतः रक्षणार्थकधातोः प्रयोगेपि भयकारणम् अत्र चोरः। व्याघ्रात् त्रायते इति यदि वदामः तर्हि व्याघ्रः इति भयहेतुः भवति, तस्मात् रक्षति बालकम्। अतः बालकः व्याघ्रात् त्रायते, बालकः चोरात् रक्षति इति। चोरात् इति भयहेतुः, चोरः अत्र भयकारणं, तस्य अपादानसंज्ञा भवति। अपादाने पंचमी, अनुक्ते अपादाने पंचमी विभक्तिः भवति इति। चोरात् बिभेति चोरात् त्रायते इति उभयत्रापि
अनेन सूत्रेण भीत्रार्थानां भयहेतुः इति सूत्रेण अपादानसंज्ञा भवति, अपादाने पंचमी विभक्तिः भवति इति तात्पर्यम्। अत्र भयहेतुः इति किमर्थम्? भीत्रार्थानां धातूनां प्रयोगे अपादानं भवति इति उच्यताम्, कारकस्य अपादानसंज्ञा भवति इति उच्यताम्। भयहेतुः इति विशेषणं किमर्थम् इति चेत् अरण्ये बिभेति त्रायते वा इत्यत्र अरण्यशब्दस्य अपादानसंज्ञा न भवेत्। यतोहि बिभेति त्रायते इति भयार्थक त्राणार्थक धातोः प्रयोगः अस्ति। भयहेतुः इति यदि न स्यात् तर्हि अरण्यशब्दस्यापि अपादानसंज्ञा स्यात्। अपादाने पंचमी भवति, पुनः अरण्यात् बिभेति इति स्यात्। यदि अरण्यमेव भयहेतुः अस्ति, भयानकमस्ति, भयङ्करमस्ति, तदा अरण्यात् बिभेति इति प्रयोगः कर्तुं शक्यते। अरण्यात् इदानीं घनं निबिडम् अरण्यमस्ति, घनम् अरण्यमस्ति, निबिडम् अरण्यमस्ति, घना जंगल है, तस्मिन् संदर्भे अरण्यं दृष्ट्वापि भयं भवति, तदा तावत् अरण्यात् बिभेति इति प्रयोगः शक्यते। परन्तु अरण्ये बिभेति इति वाक्यस्य कः आशयः इति चेत् कश्चित् इदानीम् अरण्ये अस्ति, कश्चित् अरण्ये वर्तते, तस्य भयमस्ति व्याघ्रात् अथवा अन्यस्मात् प्राणिनः, तस्मिन् संदर्भे अरण्यशब्दस्य अपादानसंज्ञा न भवेत्, अधिकरणमेव। अरण्ये इदानीं सः स्थितः, अरण्ये वर्तते, अरण्यं प्रविष्टः, अरण्यात् तस्य भयं नास्ति। इदानीम् अरण्ये व्याघ्रात् वा सिंहात् वा गजात् वा भयमस्ति। अतः यदि भयहेतुः इति यदि न स्यात् तर्हि अरण्यशब्दस्यापि अपादानं स्यात्, यतोहि बिभेति त्रायते इति भयार्थक त्रणार्थक धातूनां प्रयोगस्तु अत्र अस्ति। अतः अरण्यशब्दस्यापि अपादानसंज्ञा भवितुं शक्यते, तद् न भवेत्। अतः भयहेतुः इति उक्तम्। अत्र भयार्थक त्राणार्थक धातूनां प्रयोगः अस्ति चेदपि अरण्यम् अत्र न भयकारणम्, यतोहि अरण्यं दृष्ट्वा सः न बिभेति, भयं न प्राप्नोति, यतोहि अरण्ये एव सः अस्ति इदानीम्। अतः भयहेतुः इति वदामश्चेत् अरण्यं भयकारणं नास्ति, अतः अरण्यशब्दस्य अपादानसंज्ञा न भवति, अपि तु अग्रे आधारोऽधिकरणम् इति अधिकरणसंज्ञा, अनन्तरं सप्तम्यधिकरणे च इति सप्तमी विभक्तिः भवति इति तात्पर्यम्। अतः भयहेतुः इति विशेषणं मुख्यं। भयहेतुः इति नास्ति चेत् अरण्ये बिभेति इत्यादिषु दोषो भवति इति तात्पर्यम्। अतः भयहेतुः, भयस्य कारणं यद्वर्तते तस्यैव अपादानसंज्ञा भवति इति तात्पर्यम्। भयार्थक त्राणार्थक धातूनां प्रयोगे इति उक्तं। तर्हि के ते अन्ये धातवः इति चेत् रमेशः चोरात् उद्विजते, ओविजि भयचलनयोः इति धातुः। उद्विजते, उद्वेगः इति वर्तते। उद्विजते, विजि धातुः, उद् उपसर्गः। रमेशः चोरात् बिभेति इत्येव तात्पर्यं, भयं प्राप्नोति, तथा भयहेतुः चोरः अस्ति, अतः तस्य अपादानसंज्ञा भवति, अपादाने पंचमी भवति। एवं महेशः दुर्जनात् त्रस्यति अथवा त्रसति इति उभयथापि प्रयोगो वर्तते। त्रसी उद्वेगे इति धातुः। उद्वेगः नाम भयं, चलनं वा। अतः त्रस्यति, दुर्जनात् त्रस्यति। अत्र त्रसनं नाम भयं, भयहेतुः अत्र दुर्जनः,
महेशः दुर्जनात् भयं प्राप्नोति, अतः भयहेतोः दुर्जनस्य अपादानसंज्ञा भवति अनेन सूत्रेण, भीत्रार्थानां भयहेतुः इति सूत्रेण अपादाने पंचमी। एवं सतीशः चोरात् रक्षति, हरिः दैत्यात् अवति, अवरक्षणादौ नाम अवरक्षणे इति धातुः, एवं रक्षपालने इति धातुः। अतः एतादृश भयार्थक त्राणार्थक धातूनां प्रयोगे भयहेतोः अपादानं भवति इति तात्पर्यम्। अतः हरिः दैत्यात् अवति, हरिः दैत्यात् रक्षति इत्यर्थः। शिलीमुखैस्त्वया वीर दुर्वारैर्निर्जितो रिपुः, बिभेत्यत्यन्तमलिनो वनेऽपि कुसुमाकुले। अत्यन्तमलिनः, अत्यन्तम् अलिनः इत्यर्थः। अलिः इति अलिः इत्यस्य अर्थः द्रष्टव्यः। अलिः अलेः अलिनः इति पञ्चम्यामस्ति। अलिनः बिभेति इति कुसुमाकुले अपि वने अलिनः अत्यन्तं बिभेति इति। तत्र अलिनः बिभेति इति भयार्थक धातोः प्रयोगे अलिशब्दस्य पंचमी विभक्तिः नाम अपादानसंज्ञा अनन्तरं पंचमी विभक्तिः वर्तते। अयं श्लोकः सुभाषितरत्नभाण्डागारे वर्तते। अलिः अलति दंशे समर्थो भवति यः सः अलिः इति वृश्चिकः इत्यर्थः। अलिः वृश्चिकात् बिभेति इति तत्र तात्पर्यम्। पिशुनात् बिभेति, पिशुनात् नीचः। पिशुनः इति चुगलखोरी इति वदामः। पिशुनात् बिभेति। अयमपि श्लोकः सुभाषितरत्नभाण्डागारे अस्ति। यः पैशुनं करोति, चुगलखोरी करता है जो, उससे भी डरते हैं। अतः पिशुनात् बिभेति इत्यत्र भयहेतुः पिशुनः, तस्मात् अनेन सूत्रेण अपादानसंज्ञा अपादाने पंचमी। महतः भयात् त्रायते, स्वल्पमप्यस्य धर्मस्य महतः भयात् त्रायते इति। महतः भयात् त्रायते रक्षति इति भगवद्गीतायां द्वितीयाध्याये वर्तते। महतः भयात् त्रायते, अत्र भयहेतुः एव भयम्, अतः तस्य अपादानसंज्ञा अपादाने पंचमी। विशेषणस्यापि महतः भयात् इति नाम महाभयात् इति तात्पर्यम्। महतः इत्यस्मादपि विशेषणादपि अपादानसंज्ञा अपादाने पंचमी विभक्तिः भवति इति तात्पर्यम्। एवञ्च भयार्थकधातूनां त्राणार्थकधातूनां च प्रयोगे अपादानं भवति इति तात्पर्यम्। तत्र केवलं बिभेति त्रायते इत्यनयोः प्रयोगे एव इति नास्ति। अत एव भीत्रार्थानाम् इति सूत्रमस्ति। भयार्थकानां त्राणार्थकानाम्। अत एव अन्येषु उदाहरणेषु
त्रस्यति, अवति, रक्षति, पालयति इत्यादीनि उदाहरणानि प्रदत्तानि। मुख्यं तावत् अस्मिन् सूत्रे भयहेतुः, मुख्यबिन्दुः, मुख्यं पदमस्ति अस्मिन् सूत्रे भयहेतुः। तदस्ति चेदेव एतस्य सूत्रस्य तत्त्वं भवति, सार्थकं भवति एतत् सूत्रम्। अन्यथा अरण्ये बिभेति इत्यादिषु दोषः उक्तः एव। एवं भयार्थकाः, त्राणार्थकाः ये धातुपाठे सन्ति तेषां सर्वेषामपि प्रयोगे अनेन सूत्रेण विनापवादम् अपादानसंज्ञा वक्तुं शक्यते। अपादाने पंचमी भवति इति तात्पर्यम्। अस्मिन् सूत्रे कोऽपि संशयः अस्ति? तस्यापि भीत्रार्थानां भयहेतुः इति सूत्रविषये यमुद्दिश्य, यं पदार्थम् उद्दिश्य संज्ञा विधीयते तत् संज्ञी भवति। इदानीं भयहेतुः इति भयकारणम् उद्दिश्य अपादानसंज्ञा विधीयते। भयहेतुः नास्ति चेत् कस्य अपादानसंज्ञां वदामः? इदानीम् अवधिभूतं ध्रुवम् अवधिभूतम् इति नास्ति चेत् कस्य कृते अपादानसंज्ञां वदामः? अतः यमुद्दिश्य संज्ञां वदामः तत् संज्ञी भवति। यथा इदानीं मम नाम अस्ति शिवरामः इति। अहमेव नास्मि, मम शरीरं नास्ति, पिण्डीभूतं शरीरं नास्ति, तर्हि कस्य कृते संज्ञां वदामः? तथैव संज्ञी इत्युक्ते मम शरीरं, पिण्डीभूतं शरीरं तदस्ति चेदेव मम नाम भवति। मम नाम वक्तुं शक्यते, नामकरणं कर्तुं शक्यते। अत एव खलु जातस्य नाम कुर्यात्, नामकरणं यः उत्पन्नः तस्य नामकरणं क्रियते। अतः पदार्थः अस्ति चेत् तं पदार्थम् उद्दिश्य संज्ञा विधीयते। भयहेतुः अस्ति चेत् तदुद्दिश्य अपादान संज्ञा वक्तुं शक्यते। अवगतं वा? अतः संज्ञा संज्ञा संज्ञी इति एतद्द्वयमपि भवति संज्ञासूत्रे। संज्ञासूत्रम् इत्युक्ते तत्र संज्ञी अवश्यं भवेत्। इदानीं वृद्धिरादैच् इति सूत्रं। वृद्धिः इति संज्ञा, आदैच् इति संज्ञी। आ ऐ औ अस्ति चेदेव खलु वृद्धिसंज्ञा वक्तुं शक्यते। अदेन् गुणः अ ए ओ त्रयः सन्ति चेदेव तत्र गुणः संज्ञा वक्तुं शक्यते। ना संज्ञा इत्युक्ते नाम, नेम्। अतः भयहेतुः अस्ति वा तर्हि तस्य अपादानसंज्ञा। अवधिभूतं कारकमस्ति वा तर्हि तस्य अपादानसंज्ञा। एवं भयहेतुः कारकं भीत्रार्थानां त्राणार्थानां च धातूनां प्रयोगे भयहेतुः यः वर्तते तस्य कारकसंज्ञा भवति। तस्य इति तात्पर्यं सर्वत्रापि कारके। अतः भयहेतुः कारकं भवति, तच्च कारकम् अपादानं भवति इति तत्र वाक्यद्वयं सर्वत्र भवति। किमर्थं वाक्यद्वयम् इति चेत् तत्र आकडाराद् एका संज्ञा इति आकडाराधिकारे इदं सूत्रमस्ति। अत्र तु संज्ञाद्वयम् उच्यते, कारकसंज्ञा उच्यते, अपादानसंज्ञा अपि उच्यते। तर्हि तयोः बाध्यबाधकभावः न स्यात् इति धिया तत्र वाक्यद्वयम् उच्यते सर्वत्र।
भयहेतुः नाम भयार्थानां त्रणार्थानां च धातूनां प्रयोगे भयहेतुः कारकसंज्ञां प्राप्नोति, तच्च कारकम् अपादानं भवति इति एवं रूपेण सर्वत्रापि वाक्यद्वयं। कर्मकारकेपि एवमेव, कर्तुः क्रियया आप्तुम् इष्टतमं कारकं स्यात्, कारकसंज्ञं स्यात्, तच्च कारकं कर्मसंज्ञं स्यात् इति एवमेव सर्वत्रापि कारकप्रकरणे व्यवहारो भवति। अग्रिमं नियमं पश्यामः। पराजयरसोढः। पराजयरसोढः पराजेः प्रयोगे असह्यः अर्थः अपादानं स्यात्। पराजेः प्रयोगे असह्यः अर्थः अपादानं स्यात्। अध्ययनात् पराजयते ग्लायति इत्यर्थः। असोढः किं शत्रून् पराजयते अभिभवति इत्यर्थः। पराजेः असोढः इति पदद्वयमस्ति। पराजेः असोढः, पराजेः इत्युक्ते परा उपसर्गः जी धातुः, परा उपसर्गः जी धातुः, पराजयते विपराभ्यां जेः इति एकं सूत्रमस्ति। विजयते पराजयते इति आत्मनेपदं भवति। वस्तुतः जी धातुः परस्मैपदी अस्ति, जयति इति भवति, परन्तु परा इति अथवा वि इति उपसर्गः अस्ति चेत् पराजयते विजयते इति प्रयोगो भवति। अध्ययनात् पराजयते इति उदाहरणं दत्तम्। अत्र केवलं परा उपसर्ग जी धातुरेव भवेत्। तस्य प्रयोगे असोढः इत्युक्ते असहनीयः अर्थः, सोढुम् अशक्यः यः अर्थः, यः विषयः, यः पदार्थः, तस्य अपादानसंज्ञा भवति इति तात्पर्यम्। उदाहरणं, छात्रः अध्ययनात् पराजयते। कश्चित् छात्रः अस्ति, अध्ययनं कर्तव्यम् इत्युक्ते तस्य महान् क्लेशः, अतः तादृशस्य छात्रस्य अध्ययनमिति असहनीयः विषयो भवति। पराजेः प्रयोगे परा उपसर्गकस्य जी धातोः प्रयोगे असहनीयः विषयः कः छात्रस्य इत्युक्ते अध्ययनम्। तस्य असहनीयस्य अर्थस्य पदार्थस्य अथवा विषयस्य अपादानसंज्ञा भवति। अध्ययनात् पराजयते। पराजयते इत्युक्ते किम्? पराजितो भवति नाम आलस्यवान् भवति अथवा तस्य अनादरः अनादरविषयो भवति इति तात्पर्यं। ग्लायति इत्यर्थः नाम दुःखं भवति अथवा हर्षः न भवति, सन्तोषः न भवति इति तात्पर्यं। पराजयते इत्युक्ते ग्लायति, ग्लैहर्षक्षये नाम कश्चित् अध्यापकः अथवा माता वा पिता वा बालकं वदति चेत् सः दुःखेन अध्ययनं करोति। तादृशसन्दर्भे अध्ययनात् पराजयते नाम ग्लायति, सः बालकः ग्लायति नाम दुःखी भवति, दुःखं करोति इति तात्पर्यम्। यतोहि अध्ययनम् इति यः विषयः अस्ति तस्य बालकस्य असहनीयः सः विषयः। यतोहि सः अध्ययनं कर्तुमेव न इच्छति अथवा न शक्नोति, न प्रवर्तते। दुःखकरः विषयः, तादृशाः बहवः भवन्ति।
अध्ययनमिति कष्टकरः विषयः भवति, दुःखेन अनिवार्यं भवति, नो चेत् अग्रिमकक्षायां प्रवेशो न भवति। अतः बलात् लिखन्ति, अतः तत्र असहनीयः अर्थो भवति इति तात्पर्यम्। बालकस्य अध्ययनमिति असहनीयः विषयः, अतः तस्मात् पराजयते, नाम दुःखी भवति इति तात्पर्यम्। केवलं पराजयेः प्रयोगे एव एतत् सूत्रं प्रवर्तते। परा उपसर्गकस्य जी धातोः प्रयोगः स्यात्, क्रियापदमेव भवेत् इति नास्ति। अध्ययनात् पराजितः, अध्ययनात् पराजयत, एवं रूपेण कस्मिन्नपि लकारे अथवा कृदन्तेन वा प्रयोगः कर्तुं शक्यते, परन्तु परा उपसर्गकस्य जी धातोः एव प्रयोगः स्यात्, तदा एव तस्य प्रयोगे असहनीयस्य पदार्थस्य अपादानं भवति। अध्ययनात् पराजयते, कर्तव्यात् पराजयते। कर्तव्यं ड्यूटी इत्येव कस्यचित् दुःखकरः विषयः, कर्तव्यमिति दुःखकरं तस्य। वेतनं तु आवश्यकं, परन्तु कार्यमिति दुष्करं। तर्हि तादृशसन्दर्भेऽपि प्रयोगः कर्तुं शक्यते। असहनीयः, सोढुम् अशक्यः विषयः स्यात्, तस्य अपादानसंज्ञा भवति, अपादाने पञ्चमी। अतः अध्ययनात् पराजयते, बालकः अध्ययनात् पराजयते इति वाक्यम्। असोढः किं? शत्रून् पराजयते, शत्रून् अभिभवति, हराता है, शत्रुओं को हराता है। तान् पराजयते, नाम सः जयति इति तात्पर्यम्। अत्र तु सहनीयः एव विषयः अस्ति। शत्रवः तु सहनीयाः एव, न तु असहनीयाः। यतोहि तान् पराजयते खलु, अभिभवति, शत्रूणां पराजयं सः करोति इति चेत् तत्र शत्रवः सहनीयाः एव तेन, तदा एव खलु पराजयो भवति। अतः पराजयते इत्यस्य अत्र पराजयः इत्यर्थः। अत्र दुःखी भवति, असहनीयः अर्थः अत्र नास्ति, सहनीयः एव अर्थः अत्र वर्तते इति कृत्वा अत्र अनेन सूत्रेण अपादानं नास्ति, अत एव पञ्चमी अपि नास्ति। ये असोढः इति न वदामश्चेत् पराजयते इति पराजयेः प्रयोगः अस्ति, तेन शत्रुः इति कर्मणः अपि अपादानं स्यात्, अपादाने पञ्चमी स्यात्, शत्रुभ्यः पराजयति इति प्रयोगः स्यात्। परन्तु सहनीयः एव अत्र अर्थः वर्तते इति कृत्वा अनेन सूत्रेण अपादानं न भवेत्, अतः असोढः इति उक्तम्। असहनीयः विषयः अस्ति चेदेव अपादानं भवति। अत्र तु सहनीयः एव विषयः अस्ति, अत एव सः पराजयं करोति तेषाम्। अतः अत्र असोढः इति यदि न वदामः, शत्रून् पराजयते इत्यत्रापि अपादानं स्यात्, तदा अनिष्टम्। अतः असोढः इति पदम् उक्तम्। तेन अत्र पराजयेः प्रयोगे शत्रवः असहनीयाः न, सहनीयाः एव सन्ति, सोढव्याः एव सन्ति। अतः प्रकृतसूत्रेण अपादानं न भवति, अपादाने पञ्चमी अपि न भवति इति तात्पर्यम्। सोढः इति अत्र सह धातोः क्तप्रत्यये रूपं भवति। सह, सहते, शहमर्षणे, सह धातोः क्तप्रत्यये सोढः इति रूपं भवति। न सोढः असोढः, तदेव असहनीयः इति अर्थः लिखितः। उदाहरणम् अत्र उक्तमेव। जयति इति परस्मैपदमस्ति, पराजयते विजयते इति आत्मनेपदं, तत्र विपराभ्यां जेः इति सूत्रमस्ति। सत्यमेव जयते इत्यत्र तु जयते इति तत्र उपनिषद्वाक्यमस्ति, अतः उपनिषद् इत्युक्ते वेदतुल्या भवति, आर्षवाक्यं भवति, अतः तत्र अयं नियमः नास्ति।
अतः सत्यमेव जयते इति केवलं जयते इत्यपि तत्र प्रयोगः शक्यते, परन्तु व्यवहारे सत्यमेव जयति इत्येव वक्तव्यम्। उपनिषद्वाक्यं चेत् सत्यमेव जयते इति वक्तुं शक्यते। एतदपि अस्माभिः अवगन्तव्यम्। एवं कानिचन उदाहरणानि। कर्मकरः कर्तव्यात् पराजयते, अलसः चिन्तनात् पराजयते। चिन्तनं करणीयम् इत्युक्ते तस्य शिरोवेदना, अतः चिन्तनात् पराजयते इति चिन्तनम् इति तस्य असहनीयः विषयः। अलसः कार्यात् पराजयते, कार्यमिति अलसस्य असहनीयः विषयः। सः परीक्षायाः पराजयते, अध्येतुं शक्यते परन्तु परीक्षालेखनीया चेत् कष्टं भवति। बहवः पठन्ति परन्तु परीक्षां लेखितुं नेच्छन्ति, यतोहि परीक्षा इति तेषां कृते असहनीयः विषयः अथवा अनिष्टः विषयः, इच्छा नास्ति। तादृशसन्दर्भेपि अनेन सूत्रेण अपादानं भवति। रावणः युद्धे रामात् पराजितः, पराजितः इत्यपि प्रयोक्तुं शक्यते। रामात् पराजितः, अत्र रामः इति असहनीयः विषयः रावणस्य कृते, अतः रामशब्दस्य असहनीयस्य पदार्थस्य अपादानसंज्ञा अपादाने पंचमी विभक्तिर्भवति इति तात्पर्यम्। एवञ्च पराजेः प्रयोगे, केवलं पराजेः प्रयोगे एव असहनीयस्य पदार्थस्य अपादानसंज्ञा भवति, अपादाने पंचमी। अत्र सर्वत्रापि नाम पूर्वसूत्रेपि अनुक्तत्वं वर्तते। अनुक्ते अपादाने पंचमी स्यात्। अनुक्तं किम्? अपादानम्। उक्तं किम् इत्युक्ते कर्ता वा कर्म वा करणं वा यत्किमपि उक्तं भवितुं शक्यते, परन्तु अपादानम् अनुक्तं स्यात् तदा पंचमी इति। अतः चोरात् बिभेति त्रायते इत्यत्र वा अध्ययनात् पराजयते इत्यत्र वा कर्ता एव उक्तः अस्ति, न तु अपादानम्। अतः अपादाने पंचमी इति सूत्रेण पंचमी विभक्तिः भवति। अध्ययनात् पराजयते, कर्तव्यात् पराजयते इत्यादीनि रूपाणि साधयितुं शक्यन्ते इति तात्पर्यम्। अत्र कापि जिज्ञासा अस्ति? क्षम्यतां महोदय, अनुक्ता उक्ता पुनरेकम् एकवारं वक्तव्यं वा? अवश्यं वदामि। स्पष्टं नास्ति मम। चिन्ता नास्ति, अहं वदामि, कोऽपि क्लेशः नास्ति। द्वितीया विभक्तिप्रकरणे भवन्तः पठितवन्तः स्युः इति अहं चिन्तयामि। तत्र अभिधानञ्च प्रायेण तिङ्कृत्तद्धितसमासैः इति लिखितम्। अभिधानञ्च प्रायेण तिङ्कृत्तद्धितसमासैः। अभिधानम् इत्युक्ते उक्तम्, अभिहितम्। तिङ् कृत् तद्धित समास, एतैः अभिधानं भवति। अभिधानम् इत्युक्ते अर्थस्य कथनं भवति। इदानीं पचति, पराजयते, बिभेति इत्यादिषु किमस्ति? तिङ्, तिङ् प्रत्ययः अस्ति। तिङ् प्रत्ययस्य कः अर्थः? तिङ् प्रत्ययस्य कर्ता अर्थः प्रकृतवाक्येषु। चोरात् बिभेति अथवा त्रायते अथवा पराजयते, सर्वत्रापि बालकः, रमेशः, सतीशः एवं रूपेण कर्ता अर्थः, तिङ् प्रत्ययस्य कर्ता अर्थः। अतः कर्ता उक्तः, यतोहि पचति पकाता है, पराजयते हारता है, बिभेति डरता है,
त्रायते रक्षा करता है एवं रूपेण कर्ता अर्थः खलु सर्वत्रापि। तर्हि कर्ता उक्तः इत्यर्थः। कर्ता उक्तः चेत् अन्यत् सर्वम् अनुक्तम् इति तात्पर्यम्। अस्माकं कृते किम् अनुक्तं भवेत्? अपादानम् अनुक्तं भवेत्। इदानीं पराजयते, कः पराजयते? बालकः। तर्हि पराजयते इति ते इति तिङ् प्रत्ययेन कर्ता उक्तः, नाम तिङ् प्रत्ययस्य अर्थः कर्ता इत्यर्थः। तेन अन्यत् सर्वं यदि एकः उक्तः चेत् अन्यत् सर्वम् अनुक्तम् इति ज्ञातव्यम्। अन्यत् सर्वं नाम किम् इदानीम् अपेक्षितम्? अपादानम्। अपादानम् उक्तं वा अनुक्तं वा इति द्रष्टव्यम्। अध्ययनात् पराजयते इति पराजयते इत्यत्र तिङ् प्रत्ययेन तिप्तस् झि तिङ् प्रत्ययेन अत्र कर्ता उक्तः अस्ति। तर्हि अपादानम् अनुक्तम्। अनुक्ते अपादाने का विभक्तिः? पंचमी। अतः अध्ययनात् इति असहनीयस्य पदार्थस्य अपादानं भवति। अपादानं यदि तिङ् कृत तद्धित समासैः अनुक्तं चेत् पंचमी विभक्तिः भवति इति तात्पर्यम्। अनुक्ते अपादाने पंचमी। अपादानम् उक्तं वा द्रष्टव्यम्। केन उक्तम् इति द्रष्टव्यम्। तिङ् कृत तद्धित समास। प्रकृते तिङ् अस्ति, यतोहि क्रियापदं खलु। पराजयते, ग्लायति, बिभेति, त्रायते, एतत् सर्वं किं? क्रियापदम्। अतः अवगतं वा महोदय? कदाचित् अपादानं न उक्ता, कदाचित् संप्रदानं उक्तं चेत् कथं जानीमः? क्रियापदेन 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 क्रियापदं पश्यतु आदौ। तत्र पठति, लिखति, हसति, गच्छति एवमस्ति वा? पठ्यते, लिख्यते, हस्यते, गम्यते एवमस्ति वा? अथवा पठितं, गतं, हसितं, गतवान्, गतवती, पठितवती एवमस्ति वा? क्रिया द्रष्टव्या। क्रियापदं तिङ् कृत तद्धित समास इति उक्तं। तिङ् इत्युक्ते इदानीं पठति, पराजयते, एतत् सर्वं तिङ्। कृत इत्युक्ते कृत् प्रत्ययः अस्ति। गतवान्, गतवान् इत्युक्ते सः गतवान् खलु। तेन गतवान् इति भवति वा? न भवति। सः गतवान्, यतोहि कर्तरि अर्थे तव तु प्रत्ययः भवति भूतकाले। अतः सः गतवान्, सा गतवती, तद् गतवत् एवं रूपेण त्रिषु लिङ्गेषु कर्तरि भवति। गतं, पठितं, हसितं, तत्तु तेन गतं, तेन पठितं, तेन हसितम् इति कर्मणि भवति। अतः क्रिया द्रष्टव्या, क्रियापदं द्रष्टव्यं। तत् कथमस्ति? पठति अस्ति चेत् कः पठति इति प्रश्नः। तर्हि कर्ता इत्यर्थः। बालकः पठति। पठ्यते इत्युक्ते कः पठ्यते इति न भवति। कः ग्रन्थः पठ्यते इति प्रष्टुं शक्यते। तत्र किम् इति तात्पर्यं। किं पठ्यते, कः पठ्यते, बालकः पठ्यते इति भवति वा? न भवति। अतः क्रियापदं कथमस्ति इति द्रष्टव्यम्। अत्र पराजयते, बिभेति सर्वत्रापि तिङ् वर्तते। तिङ् यतोहि क्रियापदं खलु। तर्हि तिङ् प्रत्ययः भवति। तिप्तस् जे सिप्तस् त्वमिब्बस्मस् इत्यादि प्रत्ययाः भवन्ति। तर्हि तिङादीनां प्रयोगः अस्ति चेत् तत्र कः अर्थः? कर्ता वा कर्म वा? एतद्वयमेव भवति। कर्तरि वा कर्मणि वा लकारो भवति, अथवा भावे भूयते, हस्यते इत्यादिषु भावे। एते त्रयः एव अर्थाः। तिङ् इत्यस्य कर्ता, कर्म, भाव। तर्हि लिख्यते, पठ्यते इति चेत् कर्म, भूयते, हस्यते भावः, भवति, लिखति, हसति, गच्छति, पठति, पराजयते, ग्लायति, बिभेति, त्रायते, एतत् सर्वं कर्तरि। तर्हि कर्ता उक्तः। कर्ता उक्तः चेत् कर्म अनुक्तं, संप्रदानम् अनुक्तं, अपादानम् अनुक्तं, अधिकरणम् अनुक्तं, सर्वम् अनुक्तं। तर्हि अनुक्ते या या विभक्तिः उक्ता सा विभक्तिर्भवति।
अपादानम् अनुक्तं चेत् का विभक्तिः? अपादाने पंचमी इति पंचमी विभक्तिः। संप्रदानम् अनुक्तं चेत् का विभक्तिः? चतुर्थी संप्रदाने इति चतुर्थी विभक्तिः। करणं कर्ता च अनुक्तः चेत् का विभक्तिः? कर्तृकरणयोस्तृतीया इति तृतीया। कर्म अनुक्तं चेत् का विभक्तिः? कर्मणि द्वितीया इति द्वितीया विभक्तिः। एवं रूपेण सर्वत्रापि विभक्ति प्रकरणे अनुक्ते सा सा विभक्तिर्भवति। कर्मानुक्तं द्वितीया, करणमनुक्तं तृतीया, कर्तानुक्तः तृतीया, संप्रदानमनुक्तं चतुर्थी, अपादानमनुक्तं पंचमी, अधिकरणमनुक्तं सप्तमी। एवं रूपेण सर्वत्रापि अनुक्तम् अनुक्तम् अनुक्तम्, अनभिहितम् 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 इति सर्वत्र अस्ति। तत् कथं द्रष्टव्यम् इति चेत् क्रियापदं पश्यतु, क्रियां पश्यतु। यतोहि वाक्ये क्रिया तु भवत्येव, क्रियां विना वाक्यमेव न भवति। अतः क्रियां पश्यतु, तदा ज्ञायते तत्र क्रियापदस्य अथवा क्रियायाः कः अर्थः, कर्तरि वा कर्मणि वा भावे वा अथवा कथमस्ति तत् क्रियापदम् इति यदि अवगम्यते तर्हि तत्र कर्ता उक्तः वा कर्म उक्तं वा किम् उक्तम् इति ज्ञायते। एकम् उक्तं चेत् अन्यत् सर्वम् अनुक्तम्। इदानीं बालकः पठति इत्यत्र पठति इति कर्तार्थः, तिङ् प्रत्ययस्य कर्तार्थः, अतः बालकः इति प्रथमा एव, अभिहिते तु प्रथमैव इति उक्तम्। तत्रैव द्वितीया प्रकरणे यत्किमपि अभिहितं सर्वत्रापि प्रथमा। अपादानम् उक्तं वा प्रथमा, संप्रदानम् उक्तं वा प्रथमा, अधिकरणम् उक्तं वा प्रथमा, कर्म उक्तं वा प्रथमा, करणम् उक्तं वा प्रथमा। उक्तं चेत् सर्वत्र प्रथमा, अनुक्तं चेदेव भिन्न भिन्न विभक्तयः भवन्ति। कथं? कर्म अनुक्तं चेत् द्वितीया उक्तं खलु, द्वितीया उक्ता, करणम् अनुक्तं चेत् तृतीया उक्ता। एवं रूपेण अनुक्ते एव विशिष्टा विभक्तिः भवति, उक्ते तावत् एका एव प्रथमा। उक्ते तु प्रथमा इति तत्रैव उक्तम्। अवगतं वा? स्पष्टं महोदय, धन्यवादः। एवम्। अतः उक्तम् अनुक्तम् इति तिङ् कृत् तद्धित समास तत्र द्वितीया प्रकरणे एव आगच्छति। प्रायशः आगतं वा पठितं वा न ज्ञायते। द्वितीया प्रकरणे आदावेव अस्ति, तत्र स्पष्टं भवति। अतः तिङ् कृत् तद्धित समास एतैः उक्तम् उक्तम् इति वक्तुं शक्यते। उक्तं चेत् प्रथमा भवति, अनुक्तं चेत् या विभक्तिः उक्ता सा भवति। या विभक्तिः उक्ता इत्युक्ते कर्म अनुक्तं चेत् द्वितीया उक्ता खलु, अपादानम् अनुक्तं चेत् पंचमी उक्ता। अतः अनुक्ते या या विभक्तिः येन येन सूत्रेण उक्ता वर्तते सा एव विभक्तिः भवति इति तात्पर्यम्। ओके, तस्यापि सन्देहः? अत्र भवान् उक्तवान् पठति इति क्रियापदे कः पठति इति प्रश्नं पृच्छामः चेत् कर्ता इति उत्तरं लभ्यते। तत्र कः इत्येव प्रश्नः प्रष्टव्यः इति वयं कथं जानीमः? किम् इति अहं पृच्छामि चेत् पुस्तकम् इति उत्तरं लभ्यते। तदा वयं कर्मपदं कर्म उक्तम् इति न वदामः। कथं? तदेव अत एव कः पठति, किं पठति, कथं पठति, कुत्र पठति, एवं रूपेण प्रश्नाः भवन्ति, उत्तराण्यपि भवन्ति। परन्तु पठति इत्यस्य कः अर्थः? पठति, पढ़ता है, पठति कः? पठति इति तिङ् प्रत्ययस्य कर्ता एव अर्थः। कर्तरि एव तत्र लकारः अस्ति। पठति, पठ्यते इति चेत् कर्मणि। अत एव खलु बालकः ग्रन्थं पठति इति कर्तरि वाक्यं वा कर्मणि वाक्यं वा? कर्तरि वाक्यं खलु। कर्तरि वाक्यम् इति कथं ज्ञायते? पठति इति तिङ् प्रत्ययस्य अर्थः कर्ता अस्ति। यस्मिन् वाक्ये कर्ता प्रधानभूतः भवति तत् कर्तरि वाक्यम्।
कर्तरिप्रयोगः कर्तरिवाच्यं यत्किमपि वदन्तु यस्मिन् वाक्ये कर्म प्रधान रूपेण वर्तते तद्वाक्यं कर्मणि वाक्यं कर्मणि प्रयोगः अथवा कर्मणि वाच्यमिति उदाहरणार्थं बालकेन ग्रन्थः पठ्यते पठ्यते क्रियापदं पश्यतु ज्ञायते पठति इत्यस्य पढ़ता है पठ्यते इत्यस्य पढ़ा जाता है पढ़ता है कौन बालक पढ़ा जाता है कौन इति भवति वा न पढ़ा जाता है क्या किताब पुस्तकं पठ्यते ग्रन्थः पठ्यते इति भवति अतः बालकः ग्रन्थं पठति इति वाक्ये पठति इति क्रियापदं द्रष्टव्यं पठति इत्यत्र ति इति वर्तते खलु तिङ् तस्य कः अर्थः पढ़ता है पढ़ती है यत्किमपि नाम कर्ता अर्थः पठति इत्यस्य पढ़ा जाता है इति अर्थो वा नास्ति पठति इत्यस्य पढ़ता है पढ़ रहा है इत्यर्थः तर्हि कर्ता पढ़ रहा है या पढ़ता है कौन बालक अतः बालकः इति कर्ता नाम बालकः पठति इति ति एवं बालक इति द्वयोः सम्बन्धः अस्ति ति प्रत्ययस्य अर्थः कर्ता कर्ता स च कर्ता कः इति बालकः एवं रूपेण बालकः पुनः ति प्रत्ययस्य कर्ता इति द्वयोः साक्षात् सम्बन्धः अस्ति अतः एतद् वाक्यं कर्तरि वाक्यं भवति यतोहि कर्ता अत्र प्रधानभूतः अस्ति अतः कर्ता उक्तः कर्म अनुक्तं यतोहि कर्मणि अर्थे तिङ् अस्ति वा नास्ति कर्तरि अर्थे तिङ् वर्तते पठ्यते इत्यत्र कर्मणि अर्थे तिङ् अस्ति यतोहि पढ़ा जाता है इति तस्य अर्थः पढ़ा जाता है क्या इति प्रश्नो भवति ग्रन्थः अतः ग्रन्थः पठ्यते इति द्वयोः सम्बन्धः पठति इत्यत्र बालकः पठति इति अनयोः सम्बन्धः ग्रन्थस्य सम्बन्धः ति प्रत्ययेन नास्ति क्रियायां सर्वेषां सम्बन्धः अस्ति परन्तु ति इत्यत्र सम्बन्धः नास्ति ति इत्यत्र पठति इति ति प्रत्ययस्य सम्बन्धः बालकेन सह एव पठ्यते इत्यत्र ते इत्यस्य सम्बन्धः ग्रन्थेन सह एव न तु बालकेन एवं रूपेण कर्तरिवाक्यं कर्मणि वाक्यं यदि स्पष्टतया जानन्ति चेत् तत्र स्पष्टता भवति उक्तानुक्त व्यवस्थायाः स्पष्टता भवति अतः पठति इत्युक्ते ति प्रत्ययस्य अर्थः कर्ता एव न तु कर्म एवं पठ्यते इत्यत्र ते इत्यस्य कर्म अर्थः न तु कर्ता एवं रूपेण विषय विभागं कुर्वन्ति चेत् स्पष्टतया भवन्तः ज्ञातुं शक्नुवन्ति उक्तम् अनुक्तं चेत् एवं ततः रामः अथवा बालकः ग्रन्थं पठति इत्यत्र पठति इति ति प्रत्ययेन कर्ता उक्तः कर्म न उक्तं नाम कर्म अनुक्तम् इत्यर्थः यतोहि पुस्तकम् अथवा ग्रन्थम् इति यत् कर्म तत् ति प्रत्ययेन न उक्तम् अत एव कर्मणि द्वितीया भवति अनुक्ते कर्मणि द्वितीया नो चेत् बालकः ग्रन्थः पठति इति प्रयोगः स्यात् तथा न भवति नाम बालक ग्रंथ पढ़ता है इति भवति बालक ग्रंथ को पढ़ता है इति वाक्यं भवेत् खलु अतः पठति इत्युक्ते पढ़ता है कौन पढ़ता है बालक क्या पढ़ता है किताब पढ़ता है एवं रूपेण प्रश्नम् उत्तरं च भवति प्रश्नः उत्तरं च भवतः परस्परं स्पष्टम् इदानीं धन्यवादः अत्र वयं पराजयते इति प्रसङ्गे वाक्यद्वयं दृष्टवन्तः शत्रून् पराजयते अध्ययनात् पराजयते प्रथमवाक्यस्य वाक्ये पराजयते इति अर्थः भिन्नः द्वितीयवाक्ये अर्थः भिन्नः सत्यं शत्रून् पराजयते इत्यत्र शत्रुओं को हराता है इत्यर्थः तत्र पराजयते इत्युक्ते अन्ततो गत्वा तात्पर्यं किं हार्ना इति सामान्यतया तात्पर्यमस्ति बहु भेदः इति न
परन्तु भेदः कुत्र इत्युक्ते सहनीय असहनीय विषये भेदः अस्ति। तत्र अध्ययनम् इति सहनीयः विषयः नास्ति बालकस्य, परन्तु शत्रून् इत्यत्र शत्रवः तस्य सहनीयाः विषयाः। शत्रून् सहते खलु, तत्र अध्ययनं न सहते। अतः सन्दर्भानुसारं तत्र पराजयते इत्युक्ते ग्लायति इति लिखितं। पराजयति इत्युक्ते अभिभवति इत्यपि वक्तुं शक्यते। नाम अध्ययन से हारना, अध्ययन से हारता है इति वक्तुं शक्यते। परन्तु तत्र तथा युद्धं किं भवति, युद्धं न भवति खलु। हारना इत्युक्ते कथं भेदः दर्शनीयः इति कृत्वा तत्र ग्लायति इत्यर्थः लिखितः, तावदेव। अतः पराजयते इत्युक्ते हारना इत्येव धातोः अर्थः, अभिभवः इत्येव धातोः अर्थः। परन्तु सन्दर्भानुसारं तत्र ग्लायति इत्यर्थः अपि वक्तुं शक्यते। अतः अध्ययनात् पराजयते अभिभवति इत्यपि वक्तुं शक्यते, कोऽपि क्लेशः नास्ति। परन्तु सहनीय असहनीय विषये व्यत्यासः, तदेव मुख्यमस्ति तत्र। अत्र वयम् इदानीम् अपादानविषये एव पठामः, किन्तु शत्रून् पराजयते इति वाक्ये कर्मणि कर्मसंज्ञा भवेत्। सूत्रं पृथक् अस्ति वा? एतदेव कर्तुरीप्सिततमं कर्म इति पठितं खलु भवद्भिः। कर्तुरीप्सिततमं कर्म कर्मणि द्वितीया, तदेव, अन्यत् नास्ति, तदेव सूत्रम्। अत्र किमर्थम् उक्तम् इत्युक्ते असोढः इति न वदामश्चेत् यः सोढः तस्यापि अपादानं भवितुम् अर्हति इति दोषं दर्शयितुम् असोढः इति पदस्य प्राधान्यं दर्शयितुं शत्रून् पराजयति इति प्रत्युदाहरणं भवति। एतद् उदाहरणं न, उदाहरणं किम्, अध्ययनात् पराजयते इति सूत्रस्य उदाहरणम्। एतत् प्रत्युदाहरणं। प्रत्युदाहरणं नाम तस्य असोढः इति पदस्य सार्थक्यदर्शनाय तद् अत्यन्तम् आवश्यकम् इति कथनार्थम् एकं प्रत्युदाहरणं स्वीकृतवान्। शत्रून् पराजयते, अत्रापि पराजयते इति प्रयोगः अस्ति। असोढः इति यदि न स्यात् तर्हि शत्रुशब्दस्यापि सहनीयपदार्थस्यापि अपादानं स्यात्। तर्हि शत्रुभ्यः पराजयते इति प्रयोगः स्यात्। तर्हि अर्थः विपरीतः भवति खलु। शत्रुओं को हराता है एवं अर्थः स्यात्, तो शत्रुओं से हारना एवं अर्थः भवितुमर्हति, विपरीतः अर्थः एव भवितुमर्हति। अतः शत्रून् पराजयते एतादृशसन्दर्भे शत्रवः न सहनीयाः, सहनीयाः एव, न सहनीयाः न सन्ति, असहनीयाः न सन्ति, सहनीयाः एव। यत्र सहनीयाः सन्ति तत्र अपादानत्वं न भवति। यत्र असहनीयत्वं विद्यते तत्रैव असोढः अर्थः, सोढुम् अशक्यः अर्थः अस्ति चेदेव अपादानं भवेत्। अतः शत्रून् पराजयते इति प्रत्युदाहरणं भवति, अध्ययनात् पराजयते इति उदाहरणं भवति सूत्रस्य। अवगतम् महोदय? अवगतम्। उक्तानुक्तप्रसङ्गे एका जिज्ञासा, यथा अभिधानं प्रायेण तिङ् कृत तद्धित समासैः, तर्हि तिङ् प्रत्ययेन केवलं कर्ता कर्म तिङ् प्रत्ययेन कर्ता एतद् द्वौ एव उक्तौ, भावार्थः अपि। तिङ् प्रत्ययेन अपादान करण संप्रदान अपादान अधिकरण एते न उक्ता, कदाचित् न उक्ता। एतैः अपादान करण कृदन् प्रयोगे तद्धित समासैः उक्ताः। तिङ् प्रत्ययेन न उक्ता। तिङ् प्रत्ययेन केवलं कर्ता कर्म भावार्थे।
अवश्यम्। यदा अपादान उक्त तस्य किमपि उदाहरणं उक्तं वा? यत् अपादानस्य वा? दीयते अस्मै दानीयो विप्रः। अत्र सम्प्रदानमस्ति। अपादानं इदानीं झटिति स्मरणे न भवति। रक्षति अस्मात् इति रक्षः। रक्षः घञ् प्रत्यये। अस्तु अस्तु, इदमेव ज्ञातुम् इच्छामि यत् तिङ् प्रत्ययेन अपादानः उक्तः भवति। एवमेवम्। अस्य उदाहरणम् अन्वेषयामि। अस्मात् बिभेति इति भीष्मः। अस्मात् बिभेति भीमः। अयं भीमः अस्मात् भीमः इति न भवति। भीमादयो अपादाने इति सूत्रमस्ति। भीष्मादयो अपादाने भीष्मः बिभेति अस्मादिति भीष्मः। अपादानार्थे तत्र औणादिकप्रत्ययो भवति। अपादानार्थे चोरभीतः इति वक्तुं शक्यते वा? तत्र तु समासः अस्ति। चोरात् भीतः इति तत्र समासः। तत् अपादानार्थे चोरभीतः अपादानार्थे भवति प्रथमं। सत्यम्। अपादानार्थे पञ्चमी भवति, पञ्चम्याः समासः, पञ्चमी भयेन इति समासः। अतः चोरात् भीतः चोरभीतः इति समासः। तत्र उक्तानुक्तत्वं नास्ति। नाम भीतः इत्यनेन भीतः कः? बालकः। चोरभीतः बालकः। चोरात् भीतः चोरभीतः इति समासः। चोरभीतः कः इत्येतत् बालकः इति। अत्र अपादानम् उक्तं खलु? अत्र अपादानम् उक्तं खलु? केन उक्तम् अपादानं? बालकः चोरभीतः। सत्यं। चोरात् भीतः इति कारणात् चोरभीतः इति समासः। चोरात् बिभेति इति वाक्यमस्ति खलु? तद्वदेव चोरभीतः इत्यपि। केवलं भीतः इति तिङ् नास्ति, कृत् प्रत्ययः। निष्ठा इति इक्तः प्रत्ययः, तावदेव। तिङ् कृत् तद्धितः खलु? तिङ् चेत् बिभेति, भीतः चेत् कृत्, नाम निष्ठा। पठितं हसितं पठितः हसितः इतिवत् भीतः। भीतः कः? बालकः। बिभेति कः? बालकः। अतः भीतः इत्यनेन अपादानं न उक्तं, कर्ता एव उक्तः। अस्तु महोदय, अवगतं वा? अतः अपादानं तत्र न उक्तम्। अपादानम् एतादृशसन्दर्भेषु बिभेति अस्मादिति भीमः, बिभेति अस्मादिति भीष्मः, एतादृशसन्दर्भेषु अपादानम् अस्मादिति उच्यते खलु? अस्मादित्युक्ते पञ्चमी, पञ्चमी नाम अपादानम्। अतः भीमः इत्युक्ते यस्मात् वयं भयं प्राप्नुमः सः एव भीमः, यस्मात् वयं भयं प्राप्नुमः स एव भीष्मः। अतः भीष्मः इति अपादानार्थे वर्तते। अतः अस्मात् भीष्मः इति पुनः वाक्यं न भवति। यतोहि अस्मादिति तत्र उक्तम्, औणादिकप्रत्ययेन उक्तमस्ति, कृत्प्रत्ययेन उक्तमस्ति अपादानम्। अतः पुनः अस्मात् भीमः इति न भवति। एतद् नाम उक्तानुक्तव्यवस्थायां वारं वारं भवन्तः किञ्चित् चिन्तयन्ति चेत् अवगमनं भवति। केवलम् एतदेव मनसि स्थापनीयम्, उक्तम् अनुक्तं यत्किमपि अस्ति तिङ् कृत् तद्धित समास एतैः। क्वचित् अव्ययेनापि अस्ति इति अग्रे भवन्तः पठन्ति। अतः तिङ् कृत् तद्धित समासैः इति मुख्यविषयः। तैः अभिधानम् अनभिधानम् इति भवद्भिः ज्ञातव्यम्। ओके, सम्यक्। एवं जिज्ञासा भवेत्। अन्येपि पृच्छन्तु। अवश्यं सर्वेपि पृच्छन्तु। सर्वेषां जिज्ञासा भवतु।
इतोपि किमपि प्रष्टव्यम्? अद्य इतोपि न्यूनाः सन्ति, शनिवासरकारणेन वा अन्यकारणेन वा। पञ्चमी षष्ठी सप्तमी अत्र विभक्तित्रयम् अस्ति। एतेषु किं का विभक्तिः बृहत् कारक प्रकरणं विभक्तिप्रकरणं बृहत् अस्ति? बृहत् वा? षष्ठी किञ्चित् बृहत् अस्ति। षष्ठी प्रकरणं किञ्चित् दीर्घमस्ति। सप्तमी तु अधिका नास्ति। पञ्चमी किञ्चित्, नाम षष्ठी अधिकं, मध्यमम् अपादानम्, इतोपि न्यूनम् अधिकरणं नाम सप्तमी। सप्तमी इति लघु अस्ति, षष्ठी दीर्घा वर्तते, अपादानं नाम पञ्चमी मध्यमा। एवं रूपेण तत्र सूत्राणि सन्ति। कारकः नास्ति षष्ठी, तत्र तथापि बृहत् पाठ्यक्रमे अस्ति। यतोहि प्रथमातः आरभ्य सप्तविभक्तयः सन्ति खलु, अतः षष्ठी अपि षष्ठ्यामपि कारकत्वम् अस्ति। तत्र कारकषष्ठी इति कश्चन विषयः अस्ति। कारकार्थेपि षष्ठीविभक्तिर्भवति, सम्बन्धार्थेपि षष्ठीविभक्तिर्भवति। सम्बन्धार्थे या षष्ठी तस्याः कारकत्वं नास्ति। कर्तृकर्मणोः कृति इत्यादिभिः सूत्रैः या षष्ठी विधीयते सा तु कारकषष्ठी एव। अतः षष्ठ्याः कारकत्वं नास्ति इति न, सम्बन्धषष्ठ्याः कारकत्वं नास्ति इति तस्य तात्पर्यम्। तदग्रे वयं पठामः स्पष्टतया षष्ठीप्रकरणे। महोदय, एतत् पाठ्यक्रमं सह किं पुस्तकं पठनीयम् इति कृपया ज्ञापयन्तु। ओके अवश्यम्। पुस्तकं खलु, पुस्तकम् एकम् अस्ति, अहं दर्शयामि। वैयाकरणसिद्धान्तकौमुदी इति दृश्यते वा? विपरीतं दृश्येत कदाचित्। बालमनोरमा कस्य प्रकाशकस्य एतत्? एतत् सर्वत्र लभ्यते। मोतीलाल बनारसीदास चौखम्बा प्रतिष्ठानं सर्वत्र। बालमनोरमा तत्त्वबोधिनी संहिता कौमुदी इति वदन्ति चेत् तत्र सर्वेपि जानन्ति। तत्र देहल्यां काशी इत्यादिषु ये अटन्ति सर्वेपि जानन्ति। ये संस्कृतज्ञाः असंस्कृतज्ञाः सर्वेपि जानन्ति। प्रसिद्धा वर्तते कौमुदी। बालमनोरमा तत्त्वबोधिनी इति प्राचीनव्याख्या, नाम बहु प्रामाणिकी व्याख्या संस्कृतविषये। यदि हिन्द्याम् अपेक्षते चेत् तत्र गोविन्दाचार्यमहोदयस्य व्याकरणसिद्धान्तकौमुदी वर्तते। तदपि पुस्तकं समीचीनं यदि आवश्यकं चेत्। एतदेव एतत् सम्यक् अस्ति। नाम बालमनोरमा तत्त्वबोधिनी सरला वर्तते, सुगमा वर्तते। एतत् बालमनोरमा, बालानां मनोरमा। पुनः इतोपि संस्कृते अस्माकं ज्ञानमपि दृढं भवति, प्रामाणिकं भवति। अतः एतत् स्वीकर्तुं शक्नुवन्ति। भवन्तः वेब्सैट् मध्ये शोधं कुर्वन्ति, सर्च् कुर्वन्ति चेत् अपि लभ्यते पुस्तकम्। archive.org इत्यत्र पुस्तकानि यथेच्छं लभ्यन्ते। एतत्तु अहं PPT इत्यादिकं प्रेषयामि, तत्र कोष्टकमपि प्रेषयामि। परीक्षादृष्ट्यापि कण्ठस्थीकरणदृष्ट्यापि सुलभं भवति। इदानीम् अहमिति कृत्वा इदानीमेव न प्रेषितम्, अहं प्रेषयामि शनैः। समीचीनम्। ओके, तर्हि अग्रिमसप्ताहे पुनः मिलामः। धन्यवादः महोदय। धन्यवादः। सर्वेभ्यः धन्यवादः।